श्रीतन्त्रोक्तलक्ष्मीकवचं विनियोगः। ॐ अस्य श्रीलक्ष्मीकवचस्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्रीलक्ष्मीप्रीत्यर्थे पाठे विनियोगः। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी। जयंकरी महारौद्री सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमुञ्चतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु। धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यदि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि। सर्वपापविमुक्तः स लभते परमां गतिं। सङ्कटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि। सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः। सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते। मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि। रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः। लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके। स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे। आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः। नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रामपत्नी तु प्रत्यंगे रामेश्वरी सदावतु। विशालाक्षी योगमाया कौमारी चक्रिणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी।
कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्रे सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्रे सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं
धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुम्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम्
अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः
बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयङ्करी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी
जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुता त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् कवचास्य पठनं धनपुत्रविवर्धनं भीतिविनाशनं चैव त्रिषु लोकेषु कीर्तितं भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति
कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यदि कण्ठे च अथवा वामबाहुके यः पठेन्नियतो भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छ्रावयेदपि सर्वपापविमुक्तः स लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणादस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनीं शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासौ विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धाद्विमुच्यते मृतवस्सा जीववस्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्यते पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नित्यं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवताः बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिः सदा लक्ष्मीः भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसे ध्रुवम् श्रीतन्त्रोक्तं श्रीलक्ष्मीकवचं श्रीलक्ष्म्यार्पणमस्तु। ॐ श्रीलक्ष्म्यै नमः।